राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। राम राम राम. Welcome to all of you. Swagatam. My sincere salutations to all the elderly scholars, elderly people who are in this, who are with us in this journey of chanting Vishnu Sahasranama Stotram. And thank you for all of you for making for this class. With that, we will go directly to the shlokas that we have learnt, and we'll go a little faster. As we said in the last class, the shlokas that we have learnt will go a little faster, and then we'll learn the new shlokas. Dhanyavadaha. Rashmi. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लिप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ नेत्रे कर्णावाशाश्चिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थै यस्य विश्वं सुरनरखगो गोगिगन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे
सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः परारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महाधृदृक्
महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः उर्मी तत्र सत्यपराक्रमः सत्यपराक्रमः निमिषो निमिषस्रग्वी कंटिन्यू निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशूर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टोऽभिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः
उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायोऽव्यवस्थानः संस्थानिस्थानदो ध्रुवः परर्धः परमस्पष्टः तुष्टः पुष्टः शुभे क्षणः रामो विरामो विरतः मार्गो नेयो नयोः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञैज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोदितक्रोधः वीरबाहुर्विदारणः स्वापनस्वशोऽव्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाप्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधास्वाङ्गोदितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमादि महोदय म्यूट् मध्ये सन्ति। Sorry, I was on mute. Yes, we will learn that shloka. But Amoga, since you started, you can chant that shloka. Bhagavan Bhagahanandi. भगवान् भगहानन्दी भगवान् भगहानन्दी Vanamali Halayudhaha. वनमाली हलायुधः वनमाली हलायुधः Adityo Jyotiraदित्यः. आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः Sahishnurgati-sattamah. सहिष्णुर्गतिसत्तमः सहिष्णुर्गतिसत्तमः Three Mahaprana letters in this shloka. Bhagavan, Bha. Bha is Mahaprana. Again, Bhagaha Nandi, Bha again. Vanamali, there it is Dirgha, so we should pronounce the Dirgha. Vanamali Halayudha, Dha is Mahaprana. So note these letters while
chanting this shloka. Bhagavan Bhagaha Nandi Vanamali Halayudhaha. भगवान् भगहानन्दी वनमाली हलायुधः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः. आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः. Just I want to reiterate the fact many of you would have already noticed. If you actually have noticed each shloka in when any new shloka that we are learning, we would have chanted 8 to 10 times in the class itself. So if you pay attention and chant along with every time, by the time we end the class, the shloka you would have already memorized. So please pay attention and chant the shloka. So 10 times if you actually chant along with, you could have already memorized. So please pay attention and chant along with everyone. Dhanyavadah. Bhagavan Bhagaha Nandi Vanamali Halayudhaha Adityo Jyotiradityaha Sahishnurgati Sattamaha. भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः. Rashmi. Rashmi. sir. Sudhanva Khanda Parashuhu सुधन्वा खण्डपरशुः सुधन्वा खण्डपरशुः Daruno Dravinapradaha दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः Divasprik Sarvadrigvyasaha दिवस्पृक् सर्वदृग्व्यासः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः वाचस्पतिरयो निजः वाचस्पतिरयो निजः. Two Mahapranas in this shloka. Sudhanva, Dha is Mahaprana. Khanda Parashuhu, Kha is Mahaprana. Otherwise, comparatively simple shloka in terms of the pronunciation. Sarvadrig Vyasaha is there. Vachaspati is there. So please note these while chanting the shloka. Sudhanva Khanda Parashuhu Daruno Dravina Pradaha. सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः
दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयो निजः। उत्तमम्, धन्यवादः। ऊर्मि। त्रिसामा सामगः साम त्रिसामा सामगः साम त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् निर्वाणं भेषजं भिषक निर्वाणं भेषजं भिषक संन्यासकृच्छमः संन्यासकृच्छमश्न्तः संन्यासकृच्छमश्शान्तः निष्ठा शान्तिः परायणम् निष्ठा शान्तिः परायणम् निष्ठा शान्तिः परायणम्। Let us to note in this shloka, Trisama Samagah Sama Samagas Sama, since the Visarga is followed by Sakara, Samagas Sama, Nirvanam Bheshajam, Bha is Mahaprana there, Bhishak, Bha again is Mahaprana, Sannyasa Krichamaha, Cha is Mahaprana there. I have not highlighted here, I need to highlight, I will highlight after the class. Krichamaha Shantaha, Krichamash Shantaha, since Visarga is followed by Shakara. Again, Nishtha is Mahaprana, Shantihi Parayanam, Shantif Parayanam. So please note all these letters while chanting this shloka. Trisama Samagassama Nirvanam Bheshajam Bhishake. त्रिसामा सामगः साम त्रिसामा सामगः साम निर्वाणं भेषजं भिषक त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृच्छमशान्तः निष्ठा शान्तिः परायणम् संन्यासकृच्छमश्शान्तः निष्ठा शान्तिः परायणम् संन्यासकृच्छमश्शान्तः निष्ठा शान्तिः परायणम् त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृच्छमशान्तः निष्ठा शान्तिः परायणम् त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृच्छमश्शान्तः निष्ठा शान्तिः परायणम् त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृच्छमश्शान्तः निष्ठा शान्तिः परायणम्। इषु शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः। Let us note in the shloka, Shubhangaha, Bha is Mahaprana,
Again, Visarga is followed by Sha. Shubhanga Shantidah. Again, in the next word, Shantidah, Visarga is followed by Sakara. Shantidah Srishta. Shantidah Srishta. Again, here I have not highlighted again. My mistake. I will correct that. Kumudaha Kuvaleshayah. Kumudah Kuvaleshayah. Note that. Then again, in the second line, Vrishabhakshaha. Bha is Mahaprana there. Please note these letters while chanting the shloka. शुभांगशांति दस्रष्टा कुमुदः कुवलेशयः शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शुभांगशांति दस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः उत्तमम् रश्मि अनिवर्ते निवृत्तात्मा अनिवर्ते निवृत्तात्मा अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः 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 श्रीवत्सवक्षा श्रीवासः श्रीवत्सवक्षा श्रीवासः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीपतिः श्रीमतां वरः श्रीपतिः श्रीमतां वरः I now note that I have not highlighted many here. In this shloka to note Anivarti Nivrittatma Sankshepta Kshema Kritshivah. Cha is Mahaprana. Please note that. Then in the second line, Srivatsavakshaha Srivasaha Srivatsavaksha Srivasah Srivasa. Then Sripatihi Srimatam Varaha Sripati Srimatam Varaha. Again here Anuswara is there followed by Vakara Srimatam Varaha. Please note all this. Srivatsavaksha Srivasah Sripati Srimatam Varaha. That's how we pronounce. That's how we chant the shloka. Anivarti Nivrittatma Sankshepta Kshema Kritshivah. अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः
श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः उत्तमम् ऊर्मि श्रीदः श्रीशः श्रीनिवासः Urmi, you're there? श्रीदः श्रीशः श्रीनिवासः श्रीदः श्रीशः श्रीनिवासः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीनिधिः श्रीविभावनः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीधरः श्रीकरः श्रेयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीमान् लोकत्रयाश्रयः श्रीमान् लोकत्रयाश्रयः Many things not highlighted today. I guess highlighting has become my mistake today. I will correct that by next class. Shridah followed by Shrishah, Shrida Shrishah, again Shrishah Srinivasah, Shrisha Srinivasah, Shrida Shrisha Srinivasah. That's how it is pronounced. Srinidhihi, Dha is Mahaprana, followed by Shri Vibhavanaha, Bha is Mahaprana, Srinidhi Shri Vibhavanaha. That's how it is pronounced. Again in the second line, Sridharaha, Dha is Mahaprana, Sridharaha, Shrikaraha, Sridhara Shrikaraha, Shrikaraha, Shreyaha, Shrikara Shreyaha. Please note all these while chanting, filled with visargas. Please note and pronounce it correctly while chanting the shloka. श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीदः श्रीशः श्री Give me 1 second. There it is not, there is la and additional lakara is there. Shriman Lokatraya. So we should be able to hear it is Shriman Lokatrayashrayah. Shriman Lokatrayashrayah. So we should be able to hear both the lakaras there. Can you repeat once again? Sridharaha. श्रीधरः श्रीकरः श्रेयः
श्रीमाल्लोकत्रयाश्रयः Uttamam. Now till the full shloka. श्रीदश्रीशश्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः Uttamam. Once again, Shridah. श्रीदश्रीशश्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः Uttamam. Ishu. Swakshaswangashatanandaha स्वक्षस्वङ्गशतानन्दः स्वक्षस्वङ्गशतानन्दः Nandirjyotirganeshwaraha नन्दिर्ज्योतिर्गणेश्वरः Nandirjyotirganeshwaraha. नन्दिर्ज्योतिर्गणेश्वरः I couldn't hear properly. Ishu, can you tell that once again? Nandirjyotirganeshwaraha नन्दिर्ज्योतिर्गणेश्वरः Vijitatma Vidheyatma नन्दिर्ज्योतिर्गणेश विजितात्मा विधेयात्मा विजितात्मा विधेयात्मा Satkirtischinna Samshayah सत्कीर्तिश्छिन्न संशयः सत्कीर्तिश्छिन्न संशयः Okay, let us to note in this shloka Swakshaha Swangaha Swakshaswangaha. Again Swangaha Shatanandaha Swangas Shatanandaha Swakshaswangas Shatanandaha. That's how it is pronounced. Nandir Jyotir Ganeshwaraha Vijitatma Vidheyatma. Dha is Mahaprana. Vidheyatma Satkirtis Chinna Samshayah. Cha is Mahaprana there. Hence it is Satkirtis Chinna Samshayah. So note these letters while chanting the shloka. Swakshaswangashatanandaha Nandirjyotirganeshwaraha स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः Vijitatma Vidheyatma Satkirtischinna Samshayah विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः Swakshaswangashatanandaha Nandirjyotirganeshwaraha Vijitatma Vidheyatma Satkirtischinna Samshayah स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः Rashmi Archishmanarchitah Kumbhah अर्चिष्मानर्चितः कुम्भः अर्चिष्मानर्चितः कुम्भः Vishuddhatma Vishodhanah विशुद्धात्मा विशोधनः
विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः प्रद्युम्नो मितविक्रमः प्रद्युम्नो मितविक्रमः Let us to note in this shloka, Archishman Architah Kumbha, Bha is Mahaprana, Vishuddhatma, Dha again is Mahaprana, Vishodhanah, Dha is Mahaprana. One thing which I have forgotten to highlight, Archishman Architah Kumbha, Archishman Architah Kumbha. That since Visarga is followed by Kakara. Then in the second line, Aniruddha Aprathirathah, Ratha, Tha is Mahaprana. Aniruddha, Tha is Mahaprana. Pratiratha, Tha is Mahaprana. Please note this while chanting the shloka. Archishmanarchitah kumbha vishuddhatma vishodhanah. अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः 1 minute. Looks like I have missed one shloka here. 67, 68. Yes. Okay. 66 is there. 67 is 68. 67 is missing. Okay. Kshamyatam. I have missed the 67th shloka here. What I will do quickly is I will teach from the text. Please excuse me for this. 67th shloka I have missed. I can see 66 is here. 68 I have come to. In between I have missed one shloka. I am not sure how it missed. Kshamyatam. Yes, hope all of you can see. For today, please manage with the Sanskrit version. Later, I will try to put up the English version also. So this shloka, Udirnaha Sarvatakshuhu Anishaha, I have missed in putting in my slide. Rashmi, please chant that shloka. Why I will teach that. Udirna Sarvataschkshuhu. उदीर्णः सर्वतश्चक्षुः उदीर्णः सर्वतश्चक्षुः Anishashashvatasthiraha. अनेशः शाश्वतस्थिरः अनेशः शाश्वतस्थिरः Bhushayo Bhushano Bhutihi. भूषयो भूषणो भूतिः भूषयो भूषणो भूतिः Vishokashokanaşanah. विशोकशोकनाशनः विशोकशोकनाशनः I couldn't hear clearly, so I will teach once again. Vishokashokanaşanah. विशोकशोकनाशनः विशोकशोकनाशनः Uttamam. Even though I have not highlighted, I will tell you which are the letters that you need to note in this shloka. Udirnaha sarvataschakshuhu. Visarga is followed by sakara. Udirna sarvataschakshuhu.
Anishah Shashwat. Anishah Visarga is followed by Shakara again. Anisha Shashwata Sthirah. Tha is Mahaprana there. Shashwata Sthirah. That you note. Bhushayo. Bha is Mahaprana. Bhushano. Bha is again Mahaprana. Bhutihi. Again Bha is Mahaprana. There are 3 Mahapranas in this one pada. Bhushayo, Bhushano, Bhutihi. That's how it is pronounced. Vishokah, Shokanashanah. Hope that is clear. I will teach the full line now. Udirna sarvataschakshuhu anishashashvatasthirah. उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः. भूषयो भूषणो भूतिः विशोकः शोकनाशनः भूषयो भूषणो भूतिः विशोकः शोकनाशनः. धन्यवादः. There's one more I missed. Vishokah shokanashanah. Vishokah shokanashanah. Since Visarga is followed by Shakara. Now I'll tell the full shloka. Udirna sarvataschakshuhu anishashashvatasthirah bhushayo bhushano bhutihi vishokashokanashanah. उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः. Dhanyavadha. My sincere apologies for making this mistake, for missing one shloka. I guess the slide is deleted while I was doing some correction. I will add that while uploading the shloka in the class page. Dhanyavadha. Next, Urmi. Archishmanarchitah kumbhah. अर्चिष्मानर्चितः कुम्भः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः. विशुद्धात्मा विशोधनः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः. अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः. अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः. प्रद्युम्नोमितविक्रमः प्रद्युम्नोमितविक्रमः. Let us to note here Archishma Nachitah Kumbha Nachitah. Archishma Nachitah Kumbha. Visarga is followed by Kakara. Kumbha Bha is Mahaprana. Vishuddhatma Dha is Mahaprana. Vishodhanaha Dha again is Mahaprana. Aniruddhaha again Dha is Mahaprana. Apratirathaha Tha is Mahaprana. Please note all these letters while chanting this shloka. अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः. अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः
प्रद्युम्नो मितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः. Uttamam. We'll stop today for the new class here. We will chant all the shlokas that we learnt today. Amogha. भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् सुधन्वाखण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासः वाचस्पतिरयोनिजः सुधन्वाखण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासः वाचस्पतिरयोनिजः त्रिसामासामगः साम निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमः शान्तः निष्ठा शान्तिः परायणम् त्रिसामासामगः साम निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमः शान्तः निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः
स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः उत्तमं धन्यवादः. I'm sorry, today there was slight some highlight mistakes and one shloka I missed. I will correct that by before uploading the script on the class page. I know we are also late by 2-3 minutes, so we'll not do the practice in today. But I also have a announcement. Next week we will learn 4 to 5 shlokas through which we will be completing 700 namavalis. Afterwards, we will take a break and do the practice session. So next week we will start with the first 4 to 5 shlokas and then do the entire. We will have more time for the practice session. Then after that, which is today we are on 2nd. After 9th, 2 more classes will be for practice session from 32nd shloka till 72nd, 32 to 72 will be the practice session for next 2 weeks, not the coming week after that. So today is the 19th class. 20th class we will learn 4 shlokas. Then 21st and 22nd class will be the practice sessions for all of us. So next week we will practice once again these shlokas and then learn. As always, request is please chant the Vishnu Sahasranama every day. If you're not able to chant, please listen to Vishnu Sahasranama, and that itself will remove the kantaka that has come to the world today. Dhanyavadaha, lokaha samastaha sukino bhavantu. Ram Ram Ram.